नमस्कारः, स्वागतमत्र भवतां भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे। अहमस्मि बलदेवानन्दसागरः। सम्प्रति अद्यतनवार्ताः। अमेरिका यात्रायाः द्वितीये चरणे प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य प्रातः वाशिङ्ग्टन् नगरं सम्प्राप्तः। वाशिङ्ग्टन् नगरे असौ अमेरिका राष्ट्रपतिं बराक ओबामा वर्यं मिलिष्यति। नेतृद्वयस्य मध्ये अद्य उभय पार्श्विकान् विषयान् अभिलक्ष्य उपवेशनं भविष्यति, अथ च कतिपयाः सन्धयः हस्ताक्षरैः प्रमाणयिष्यन्ते इत्याकल्प्यते। राष्ट्रपतिः ओबामा नरेन्द्र मोदिनः सम्मानने भोजमेकं समायोजयत्। स्वीय अमेरिका प्रवासावसरे न्यूयॉर्क नगरे भाषमाणः प्रधानमन्त्री आतंक समाह्वानानां भीतिम् अपाकुर्वन् न्यगादीत् यत् भारते एते आतंकवादिनः स्वीय कुचेष्टितं विस्तारयितुं नैव शक्ष्यन्ति। अलकायदा प्रभावतर्कम् अपाकुर्वन् प्रधानमन्त्री श्री मोदी प्रावोचत् यत् भारतीय समाजः परमार्थेन अहिंसा सिद्धान्तम् अनुसरति। तेन सविशेषमिदम् आश्वासितं यत् भारतीयाः मुस्लिम जनाः अलकायदा कुचेष्टितं विफलीकरिष्यन्ति। भारतीय खाद्य सुरक्षा कार्यक्रमस्य किञ्चिदपि व्यवकलनं निराकुर्वन् प्रधानमन्त्री अब्रवीत् यत् भारत सदृशाय राष्ट्राय एतादृक् कार्यक्रमः परमावश्यकोऽस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी न्यूयॉर्क नगरे गतदिने विभिन्नानां समूहानां प्रमुखान् अमिलत्। असौ भारते निवेशार्थम् एतान् निवेशकान् समामन्त्रयत्। तेन इदम् उदीरितं यत् चिन्तामुक्तैः तैः निवेशकैः भारते निवेशः करणीयः। एआईएडीएमके नेता ओ पन्नीरसेल्वम् गतदिने चेन्नई नगरे राजभवने आयोजिते निराडम्बर कार्यक्रमे तमिलनाडु राज्यस्य नूतन मुख्यमन्त्रित्वेन प्रतिज्ञापितः। दिनद्वय पूर्वं कर्णाटक उच्च न्यायालयेन आयाद अधिक संपत्ति संधारण प्रकरणे जयललिता वर्ष चतुष्टयात्मकेन कारादण्डेन दण्डिता आसीत्। तदनु राज्यपालेन के रोशैया महोदयेन पन्नीरसेल्वम् मुख्यमन्त्रित्वेन प्रतिश्रावितोऽस्ति। तेन सह तस्य मन्त्रिमण्डलीयाः सहयोगिनोऽपि प्रतिज्ञापिताः। अत्रान्तरे जयललितया गतदिने कर्णाटक उच्च न्यायालये प्रत्याभूति प्राप्त्यर्थम् आवेदनमेकम् उपस्थापितम्। आयुर्वेदस्य वैश्विक प्रचारार्थं प्रशासनं नवदिल्ल्यां नवंबर मासे सप्तम दिनांकादारभ्य नवम दिवस पर्यन्तं विश्व आयुर्वेद सम्मेलनमेकं आयोजयिता। केन्द्रीय स्वास्थ्य मन्त्रिणा हर्षवर्धनेन एतत् विज्ञापितम्। सम्मेलनेऽस्मिन् चतुर्विंशतेः देशानां स्वास्थ्य मन्त्रिणः सहभागित्वम् आवक्ष्यन्ति। दिल्ल्याः संस्कृत अकादम्या गतदिने हिन्दी भवन सभागारे आयोजिते विद्यालयीय महाविद्यालयीय संस्कृत सेवा सम्मान समारोहे त्रिशताधिकाः संस्कृत शिक्षकाः सभाजिताः। अवसरेऽस्मिन् एतत् कार्यक्रमस्य मुख्य अतिथिः दिल्ली प्रशासनस्य भाषा कला संस्कृति विभागस्य सचिवः सज्जन सिंह यादवः ब्रवीत् यत् संस्कृतभाषाणां सर्वासां भाषाणां जननी अस्ति। तेन उदीरितं यत् ये जनाः अन्तर्जाल माध्यमेन संस्कृतं ज्ञातुं पठितुं च वाञ्छन्ति तेभ्यः संस्कृत शिक्षणस्य सौविध्यं नूनम् उपलभ्येत। एतत् कार्यक्रमस्य अध्यक्षं सर्वोच्च न्यायालयस्य प्राक्तन न्यायाधीश श्रीधर महोदयः निर्वहत्। अवसरेऽस्मिन् अकादम्याः सचिवं डॉ धर्मेन्द्र कुमारं समेत्य अनेके गणमान्याः जनाः समुपस्थिताः आसन्। एशिया क्रीडास्पर्धानां दशमे दिवसे डिस्कस थ्रो अन्त्यस्पर्धायाः महिलावर्गे सीमा पुनिया सुवर्णपदकं विजितवती। अपरतः नवीन कुमारेण कांस्यपदकम् अधिगतम्। एशिया क्षेत्रीय क्रीडा स्पर्धा क्रमे टेनिस स्पर्धायां भारतस्य सानिया मिर्जा साकेत विनयनीति युगलेन सुवर्णपदकं विजितम्। अनेन सहैव सम्पन्नतामेति संस्कृतवार्ता प्रसारणमिदं। श्वः नूतनाः वार्ताः आदाय पुनः आगमिष्यामः। भवेत्तावच्छुभं, मङ्गलम्।